ॐ नमो भगवते वासुदेवाय। द्वितीयस्कन्धः अथ सप्तमोऽध्यायः। ब्रह्म उवाच यत्रोद्यदक्षितिदलो धरणाय बिभ्रद् क्रौण्डीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागदमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार जादोरुचेरजनयत्सुयमान् सुयज्ञ आकूदीसूनुरमरानद दक्षिणायां लोकत्रयस्य महतीमहरद्यदार्तिं स्वायम्भुवेन मनुना हरिरित्यनुक्तः जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं बभिरात्मगतिं स्वमात्रे ऊचेयया शमलं गुणसङ्गपङ्गम् अस्मिन् विधूय कपिलस्य गदिं प्रपेदे अत्रेरपत्यमभिकांशद आहतुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमा पुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोकसुसृक्षया मे आदौ सनात् स्वतपः स चतुस्सनोऽभूत् प्राकल्पसम्प्लव विनष्टमहात्मकतत्त्वं सम्यग् जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुःखितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपप्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गपृतना खडितुं न शेकुः कामं दहन्ति कृतिनो ननुरोक्षदृष्ट्या रोषं दहन्तमुदतेन दहन्त्यसह्यं सोऽयं ददन्तमलं प्रविशन् बिभेदि कामः कथं नु पुनरस्य मनश्रयेत विद्धसपत्न्युदिदपत्रिभिरन्दिराज्ञो बालोऽपि सन्नुपगतस्तपपे सेवनानि तस्मा अदाद्रुवगतिं गृणते प्रसन्नो दिव्यास्तु वन्ति मुनयो यदुपर्यदस्तात् यद्वेनमुत्पदगदं द्विजवाक्यवज्रविप्लुष्टपौरुषभगं निरये पतन्दं त्वार्तार्थितो जगदि पुत्रपदं च लेभे दुग्धावसूनि वसुधा सकलानि येन नाभेरसा वृषभ आस सुदेवि सूनुर्यो वै चचार समदृग्जडयोगचर्यां यत्पारमहंस्य मृषयः पदमामनन्दी स्वस्थः प्रशान्तकरणः परिमुक्तसङ्गः सत्रे ममास भगवान् हयशीरशाधो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिल देवतात्मा वाचो बभूवुरुषति श्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिल जीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरोदधावमरदानवयूतपानाम् उन्मत्ताममृदलब्धय आदिदेवः पृष्ठेन कच्चपवपूर्विदधार गोत्रं निद्राक्षणोद्रिपरिवर्तकषाणकण्डूः त्रैविष्टपोरुभयकासनिसृंहरूपं कृत्वा भ्रमद्भ्रूकुडिदंष्ट्रकराळवक्त्रं दैत्येन्द्रमाशु गदयाभिपदन्दमारारुद्धौ निपात्य विदधार नखैस्फुरन्तम् अन्धः सरस्युरुबलेन पदे गृहीतो ग्राहेण यूदपदिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिल लोकनाथ तीर्थश्रवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रहेय चक्रायुधपदगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाड्य तस्मात् अस्ते प्रगृह्य भगवन् कृपयो जहार ज्यायान् गुणैरभवरजोऽप्यदिदे सुतानां लोकान् विचक्रम इमान् यदधादि यज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन
याच्चामृते पदिचरन् प्रभुभिर्न चाल्यक नार्थो बलेरयमुरुक्रमपादशौचम् आपश्यिकादृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्य दात्मानमङ्गशिरसा करये भीमेने तुभ्यं च नारद भृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतात्मसतत्त्वदीपं यद्वासुदेव शरणा विदुरञ्जसैव चक्रं च दिश्वविहदं दशसुत्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमं यददात् स्वकीर्तिं सत्ये त्रिपृष्ठ उशतिं प्रधयंश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुरुरुजां रुज आशु हन्ति यज्ञे च भागम् अमृतायुरवावरुन्ध आयुश्च वेदम् अनुशास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मदृगुजुत्थितपदं नरकार्तिलिप्सु उद्यन्त्यथावनिकण्टकमुग्रवीर्यस्त्रिपः सप्त कृत्वा उरुधारः परश्वदेन अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयिदानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्चत् यस्मा अदादुदधिरूढभयाङ्गवेपो मार्गं सपद्यरिपुरं हरवद्दिदक्षोको दूरे सुहृन्मदिदरोष सुदोष दृष्ट्या तादप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्नमकेन्द्रवाहन् अन्तर्विडम्बिदगुब्जुष ऊढहासं सद्योऽसुभिस्सक विनेष्यदिदारहर्तुर् विस्फूर्जितैर्धनुष उच्चरतोदितैन्यैः भूमे सुरेतरवरूदविमर्दितायाः क्लेशव्ययाय कलयासिद कृष्णकेशकां जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबद्धनानि तोकेन जीवकरणं यदुलूकिकायां त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गदान्तरगतेन दिविस्पृशोर्वा उन्मूलनं त्वितरधार्तजनुनयोर्न भाव्यम् यद्वै वज्रजे व्रजपशून् विशतो यपीतान् पालां स्वजीवयदनुग्रहदृष्टिवृष्ट्यां त्वच्छुद्धयेदि विषवीर्यविलोलजिह्वम् उच्चाडयिष्यदुरगं विहरन् धृतान्यां तत्कर्म दिव्यमिव यन्निशि निश्चयानं दावाग्निना शुजीवने परिदह्यमाने उन्नेष्यति व्रजमदोपसिदान्तकालं नेत्रे पिधाद्य दबडो न निगम्य वीर्यः गृह्णीत यद्यदुपबन्धममुष्य मातां शुल्बं सुतस्य न तु तत्तदमुष्यमादि यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमना प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयाद्वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अह्यापृतं निशिशयानमधिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिकते व्रजपिप्लवाय देवेऽपि वर्षति पशून् कृपयारिरक्षु दर्तोचिलीर्द्रमिव सप्तदिनानि सप्तवर्षो महीन्द्रमनखैककरे सलीलम् क्रीडन् वने निशि निशाकररश्मिगौर्यां रासोन्मुखकळपदायतमूर्छितेन उद्दीपितस्मरुरुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरोधनदानुगस्य ये च प्रलम्बकरदुर्धरकेश्यरिष्टम् अल्लेभगं सयवनाकुजपौण्ड्रकाद्याः अन्ये च श्वालगपिबलद्ददन्तवक्त्र सप्तोऽक्षरम्बरविधूरधरुक्मिमुख्याः एवामृते समधिशालिन आप्तचापाकां काम्बोजमत्स्य कुरुकय्यसृजञ्जयाद्याकां यास्यन्त्यदर्शनमलं बलपार्थ भीम
व्याजाह्वनेन शरिणा निलयं त्वदीयं कालेन मीलितधियामवश्ययुष्णां स्तोगायुषां स्वनिगमो बदरूरपारकम् आविर्हितस्त्वनुयुगं स हि सत्यवत्यां वेदद्रुमं विडपशो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां पूर्भिमयान विहिताभिरदृश्यदुर्भिः लोकान् क्नदामधिविमोकमधिप्रलोभं वेषं विधाय बहुभाष्य ददौर्पधर्म्यं यर्ह्यालयेष्वपि सदां न करे कथा स्युः पाखण्डिना द्विजनना वृषला नृदेवाः स्वाहा स्वदा वषडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोकमृषयो न वये प्रजेशाः स्थाने च धर्ममकमन्वमरावनीशाः अन्धे त्वधर्मकरमन्युवशासुराद्या माया विभूतय इमा पूरुषशक्तिभाजा विष्णोर्नुवीर्यगणां कथमोर्ह्यतीश यः प्रार्थिनवान्यभि कविर्विममे रजांसि चक्षभं यस्वरं साखलता त्रिपृष्टां यस्मात्तृसाम्य सदनादुरुकम्बयानं नादं विदाम्यकममी मुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतो परेये गायन् गुणान् दशशतानन आदिदेवतां शेषोऽधुनापि समवस्य दिनास्य पारं येषां स एव भगवान् दययेदनन्दकम् सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ते दुस्तरामतितरन्ति च देवमायां नैषाममाकमिति धीशृङ्गालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवान् ददैत्यवर्यकां पत्नी मनोस च मनुश्च तदात्मजाश्च प्राचीनबर्हिर्भुरङ्ग उदध्रुवश्च इक्ष्वाकुलैरमुचुकुन्दविदेकगान्धीरक्वम्बरीश सगरा गयनाकुशाद्याः मान्द्रा मान्दात्रकलर्कशदनुद्वुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपकां सौभर्युतङ्गशिबिरदेवलपिप्पलादः सारस्वतोतव पराशरभूमिषेणाकां येने विभीषणकनुमधुवेन्द्रदत्तः पार्थादिष्टशेण विदुरश्रुतदेववर्याकां ते वै विदन्त्यति तरन्ति च देवमायां स्त्रीशूद्रगुणशबरा अभिपापजीवाकां यद्यद्भुतक्रमपरायणशीलशिक्षा तिर्यञ्जना अपि किमु श्रुतधारयाणे शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसदपरमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमानां तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेदि यद्विदुरजस्रसुखं विशोकं सन्द्रञ्जियं यजशदोतमकर्तहेतिं जह्युस्वराडिव निपानकनित्रमिन्द्रः सश्रेयसामभिविधुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमेनु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यते जगां सोऽयं ते विहितदास्त भगवान् विश्वभावेनः समासेन करेणाद्यदस्यस्मात् सदसच्च यत् इदं भागवतं नाम यन्मे भगवदोदितं सङ्ग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति सङ्कल्प्य वर्णय मायां वर्णयदो मुष्य ईश्वरस्यानुमोदतः शृण्वद श्रद्धया नित्यं माययात्मा न मुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।